तामर शिरस्तट रत्न दीप्ति तुया विभासि चरणाम्बुजयुग्ममीसम् अर्हन्ते मुन्नते पद पदमाभिनमे तन्मूर्ति शुद्ध विधिं करेसि। अथ पौर्वाणिक देववंदनायां पूर्वाचार्य केवण सकर्षार्थं भाव पूजा वंदनस्तव समेतं श्री पंच महागुरु भक्ति बस्तर कायस्वर्गम कुर्व्यम नौवार्णमुकार तिमा जिनस्य संस्नापयन्ति पुरभूत मुखादयष्ट सद्भाव लब्धि समयादि निमित्त योगा तथैव मुज्ज्वल दिया कुसुमं छिपामि दिव्य पुष्पांजलि छिपामि। पीठक्लप्ते विशदाक्षतोदयी श्रीप्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चंद्रवशीति वार्तां सत्यापयन्ति श्रियां लिखामि। ॐ ह्रीं रं श्रीकारलेखनं करोमि। कनकाद्रिनिभं कम्रं पावनं पूर्णकारणं स्थापयामि परमपीठं जिनस्नाय भक्तिता। ॐ ह्रीं परमपीठ स्थापनं करोमि। अमर सुदर्पण पीठ कुंभ तालध्वजा तप निवारक भूषिताग्रे वर्धस्य नंद जय पाठ पदावलिभि सिंहासने जिन भवन्ते महं श्रयामि। वृष्वादिषु वीरान्तान् जन्माप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सवम्। ॐ ह्रीं श्री दरम्यान भगवान पांडुशिला पीठे सिंहासने तिष्ठ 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 हे भगवान नमोस्तु। नमो सर्वर्य विधौ सुरेन्द्र क्षीराब्धिवारिभिरपूरय दुग्धकुम्भ तस्यां दृशानिव विभावयथार्णयीयान् संस्थापये कुसुम चंदन भूषिताग्रान् शातकुम्भे कम्बोधान् क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चंदनादि सुचर्चितान्। ॐ ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घले आनंद निर्भर सुरे परमादिगानै वादित्र पूरे जय शब्द कला प्रशस्तै उद्गीयमान जगति पति कीर्ति में नाम पीठस्थलीं वसुविधार्चर्योल्लसामि। ॐ ह्रीं श्रीताय जिनाय अर्घं निरपामति स्वाहा। दैनिगणैरपि हीनतप्त गत्वापि भक्तिवशदा परमादिदेव त्वं सीय कल्मष गणोन्मथनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरुते भगवते श्रीमते पवित्रतल्जन्विंशति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरमादिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। सकल भुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविष्माप्तं स्नातकं स्नाप्याम। यदिष्वारा बिंदु एकगुणा प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलेन स्नापमिति स्वाहा। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जय जय दय दय पच पच पाचय पाचय। ॐ नमो अर्हं झं झीं छीं हं शा झं वं रा या शा छां छीं छूं छे छै चौं छों छों छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमोरते भगवते श्रीमते। ठाटस्माकं परम पूज्य संत श्रोमणी आचार्य श्रेष्ठ गुरुवर श्री विद्यासागर जी महामुनिंद्र आरोग्याथम समस्त आदिवादिवादन ज्ञापक समण श्री समय सागर जी श्री योग सागर जी श्री नियम सागर जी ज्ञानोदय व्यापक समण श्री सुधा सागर जी अक्षय सागर जी आदि समस्त राजा आरोग्यार्थम भारत में जितने आचार्य मुनि आर्य का संघ समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। युष्माकं कार्यसिद्ध्यार्थं सर्वविघ्नवार्थं श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। श्रावक श्रेष्ठ श्रीमती सुशीला जी नवनीत जी मनीषा जी भव्या जी खुशबू जी हर्षवर्धन जी मंगलेवास निवासना समस्त परिवार से श्रावक श्रेष्ठ श्रीमान राजेश जी रेणु जी अरिहंत जी सिद्धांत जी आशीष जी रुचिका जी पीयूष जी प्रांजल जी निर्माण विहार दिल्ली निवासना समस्त परिवार आदित्य जी प्रज्ञा जी विवाप लक्ष्मी इंदिरा जैन राजन जैन ममता जैन विमल जैन किरण जैन जैन महावीर नमकीन परिवार इंद्रन साड़ी कोटा निवासना समस्त परिवार श्रीमती संतोष जी जैन आरोग्यार्थम शीघ्र स्वास्थ्यार्थम समस्त प्रकार के रोग निवारणार्थम श्रीमती संतोष जैन के स्वास्थ्य लाभ की विशेष मंगल भावना मुजफ्फरनगर निवासना किंजन जी शाह मनीष जी शाह आभार में यूएस अहमदाबाद से समस्त परिवार से श्री श्री रत्नेश जैन अभिषेक जैन शांति शशिकांता जी विपिन जी अनिल जी सुनीता जी सरल जी पौर्विक जी विदित जी अंकित जी देवेश जी अनिल जी जैन छिंदवाड़ा जबलपुर गोटेगांव गंजबाशा निवासना विमल कुमार जी सरिता जी अभिषेक जी राहुल जी अनुराग जी आर्यमन जी अनाना जी मनीषका जी गुवाहाटी आसाम निवासना समस्त परिवार से उपस्थित समस्त रामस्ताप का नाम समस्त दिगंबर जैन समाज भारत वर्षण श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्धार्थं सर्वगणमार्थं श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। समस्त शांति अर्थ परिवार श्री शांति भट्टारक पादवत प्रसाद सद्धर्म श्री बलायु आरोग्य ऐश्वर्य विवृद्धिरस्तु सद्धर्म स्वशिष्य परस्वर्ग प्रसन्तुनः। ओम वृषवाद श्रीवर्धमान पर्यंता चतुर्विंशति अरहंतो भगवंता सर्वज्ञ परमंगल नामदेव समस्त शांति अर्थ परिवारी मुत्र च सिद्धिं तन्वन्तु सद्धर्म कार्येषु ये मुत्र च सिद्धिं प्रच्छन्तु नः। ओम नमो रते भगवते श्रीमते श्रीमत्पासिथंकराय श्रीमद्रत्नतरूपाय दिव्य तेजमूर्ताय प्रभामंडल मंडिताय द्वादश गण सहिताय चतुष्टाय सहिताय शमोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश षट्चत्वारिंश गण सहिताय परमेष्टि परम परिताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक मही व्याप्त अनंत संसार चक्र परिवर्तनानंत ज्ञान दर्शन भी सुखदाय त्रिलोक शंकराय सत्य ज्ञानाय सद्ब्रह्मण भरत मंडल मंडिताय ऋषि अर्क श्रावक श्राविका प्रमुख छत्र संगुप सर्ग विनाशनाय घाति कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठ शिवन संतोष श्रीमती संतोष जी जैन शीघ्र स्वास्थ्यार्थम मुजफ्फरनगर निवासना समस्त परिवार किंजन सामानी जी शाह भार में व्यासी अहमदाबाद से आदित्य प्रज्ञा जी विभा लक्ष्मी इंदिरा जी जैन राजेंद्र ममता विमल जैन किरण जैन जैन महावीर नमकीन परिवार इंद्रान साड़ी कोटा निवासना राजेश जी जैन रेणु जैन अरिहंत जैन सिद्धांत जैन आशीष जैन रुचिका जैन पीहा जी प्रांजन जैन निर्माण विहार दिल्ली निवासना समस्त परिवार से रविश कुमार जी सुलेखा जी सिंघई। रचित जी, अश्मिता जी, रजित जी, सिंघई भोपाल निवास समस्या, रत्नेश जैन, अभिषेक जैन, शशिकांता जी, विपिन जी, अनिल जी, सुनीता जी, सरल जी जैन, पौरविक जी, विदित जैन, अंकित जैन, देवेश जैन, छिंदवाड़ा जबलपुर गुड्डेगांव गंजवासा निवास अनिल जी समस्त परिवार से, विमल कुमार जी जैन, सरिता जी जैन, अभिषेक जैन, राहुल जैन, अनुराग जैन, आर्यमन जैन, आहिना जैन, मिश्का जैन, गुवाहाटी असम निवासना, श्रीमती सुशीला जी जैन, नवनीत जी, मनीषा जी, भव्या जी, खुशबू जी, हर्षवर्धन जी, मंगलीवास निवासना समस्त परिवार से, किरण कुमार, किरण जैन, अभिषेक जैन, शामली जैन, पूर्ण जैन, मित्तल जैन, रामगंज अजमेर निवासना, रेखा जैन, ऋतु जैन, भूपेंद्र जैन, शाहुला मदारगेट अजमेर निवासना समस्त परिवार से, प्रेमचंद जी, सुशीला जी, बोरखड़िया निवास, बसंत गुहार कोटा निवास समस्त परिवार, कमलेश कुमार जी, रतनलाल जी शाह नाहर मुंबई निवासना समस्त परिवार से, समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता परिवार से, व्याधिम घिनंतु व्याधिम घिनंतु व्याधिम घिनंतु। श्री जिन अभिषेक पुनरस्माकं सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनं भवतु। ओम नमो रते भगवते प्रक्षीणास्ते दुष्कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वरोग मृत्युविनाशनाय सर्वपर्क शत्रुभद्र विनाशनाय सर्वभ्रष्ट शांतिकराय ओम भ्राम भ्रीम ह्रूम भ्राभुरास्य अवसनमा मम सर्वविघ्न शांतिं कुरु कुरु मा सतुष्टिं कुरु कुरु मा सपुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं वली कामं क्रोधं पापं वैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वचोर्दुष्टभयं सर्वसर्वसिंहादिभयं सर्वग्रहभयं सर्वदोषव्याधिं डाम्रं च सर्वपरिमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जलरोगं हृदयरोगं मधुरोगं कर्णरोगं फंकसरोगं कैंसर रोग समस्त रोगम च नरमारे गजस्सुगो महिषमारे सर्वास्थिधान विक्षुब्ध गुलपत्र पुष्प फलमारे राष्ट्रमारे क्रूर वैताल साकनी डाकनी भयानी सर्ववेदनीयम सर्वमोहनीयम सर्वास्मारे अस्माकं समस्त संधारता परिवारस्य अशुभ करंजन दुःखानि अशुभ करंजन दुःखानि अशुभ करंजन दुःखानि दुष्टजन कृतान मंत्र तंत्र दृष्टि मिष्टि छल क्षेत्र दोषान सर्व दुष्ट देवदानव भिन्न सिंह निकृत दोषान सरष्टकुलीन नागजनित विस्मयानि स्थावर जंगम ऋषिक सर्पादि कृत दोषान दोषान विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं सभ्य श्री दिगंबर जन ज्ञानोदिति छितनारेलस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण कर्षण संपन्नार्थम चक्रम विक्रम सत्व तेजो बल सौर वीर शांति पूरा पूरा सर्जीवानंद सर्जनानंद सर्वव्यानंद सर्वगोकुलानंद सर्वराजानंद सर्वग्राम नगर खेट करवट मट्ट पत्तन दौर्मुख संभानंदन सर्वानंदनम कुरु कुरु स्वाहा। यस् सुखम त्रिशुलोकेषु व्याधि वृषम मर्तम अभ्यम क्षयरोगं स्वस्थस्तु विधेते श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यमारोग्यमस्तु अस्माकं समस्त शांतिर्थ परिवार तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु गोत्र धन्दानि सदा सन्तु सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं ऐं परमस्य अवसना विद्यान वृन्ताणं रोम सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं परमस्य अवसना विद्यान वृन्ताणं रोम सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं परमस्य अवसना विद्यान वृन्ताणं रोम सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं जगच्छान्तिकराय श्री शांतिनाथन सर्वद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगच्छान्तिकराय श्री शांतिनाथन सर्वद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगच्छान्तिकराय श्री शांतिनाथन सर्वद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अर्हं नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अर्हं नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अर्हं नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष रिष्टमारक मुनिश्वतनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष रिष्टमारक मुनिश्वतनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष रिष्टमारक मुनिश्वतनाथाय नमः। आयुर्वल्य विलासं सकल सुखफलेतरसल्पं धीरं वीरं शरीरं निच्छुतकृत्यं शुद्धिं वृद्धिं समृद्धि प्रतन्दुच्चैं प्रतापं कान्तिं शान्तिं समाधि वितता जगत्माम् उत्मां शान्तिधारा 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 सम्पूजकानां प्रतिपालकानां समान तपोधनानां देशस्य राष्ट्रस्य पुरस्सरज्ञ करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र। छत्रत्रयं तव विभाति शशांक कांत मुच्चैस्ततं स्थिगत भानुकर प्रतापं मुक्ताफल प्रकर जाल बिभ्रद शोभं प्रख्यापयस्त्रिजगता परमेश्वरतम। ओम ह्रीं अश्वत्थ छत्रत्रयं स्थापयामि। कुन्दावदाते चल चामर चारु शोभं बिभ्राजते तब बपु कल धौत कांतम उच्च शशांक शुचि निर्झर बारी धारे मुच्चैस्तटं सुरगिरेरिवशात कौमम्। ॐ ह्रीं अष्टपदे चमृद्धं स्थापयामि। पानी।